भयारुजस्रं हरे राम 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 हरे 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 कृष्ण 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 हरे हरे जले विष्णु कृष्ण हरे हरे भयारुजस्रं हरे राम राम हरे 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 कृष्ण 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 हरे हरे जले विष्णु कृष्ण हरे हरे सविताः परिसुषव्यादिषु वर्तमानाः संकीर्त्य नारायण शब्दमातं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि सविताः येषु सव्यादिषु वर्तमानाः संगीत्य नारायण शब्दमात्रं विमुक्तदुःखः सुखिनो भवन्तु कायेन बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि ಅದು ಚುಡಿಲ್ಲ ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಂ सविताः परिसुषव्यादिषु वर्तमानाः संकीर्त्य नारायण शब्दमातं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि सविताः येषु सव्यादिषु वर्तमानाः संगीत्य नारायण शब्दमात्रं विमुक्तदुःखः सुखिनो भवन्तु कायेन बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि ಅದು ಚುಡಿಲ್ಲ ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಂ राम रसायन तुम्हारे पास सदा रहो ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अदशोऽहं प्रश्नासस्य शाखा पुनः प्रवृद्धा विषयप्रवालाः अदशमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमन्ये तदुपलभ्यते कान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता